बालकः पुस्तकं पठति। दूरे अस्ति माते జూమ్ కరోతు భవాన్ ఆం మాతాజీ కరోమి జూమ్ కర్ ఇప్పుడు వచ్చిందండి అలా सम्यक् सम्यक् एकः एकं वाक्यं पठति एकः एकं वाक्यं पठति पठति बालकः पठति द्वितीयवाक्यं बालकः पुस्तकं पठति। तृतीयवाक्यं बालकः लेखन्या लिखति। उत्तमं चतुर्थवाक्यं बालकः मित्राय फलं ददाति। दृष्ट्वा पठन्तु चतुर्थवाक्यं किमस्ति बालकः मित्राय फलं ददाति। चतुर्थवाक्यं आं माताजि दृष्ट्वा पठतु राघवेन्द्र महोदय आं चतुर्थवाक्यं चतुर्थवाक्यं बालकः मित्राय फलं ददाति కిందకి పైకి కిందకి పడినట్టుంది లేదు ఇది 4 మధ్యలో ఒకటి ఎగిరిపోయింది మధ్యలో ఒకటి కిందకి పైకి అయినాయి మాతాజీ వేరే చూస్తే అయితే మాతాజీ 2 సార్లు పంపించారు రెండిట్లోనూ అదే ఉంది మాతాజీ చతుర్థవాక్యం బాలకः మిత్రాయ విద్యాలయం గచ్చ मित्राय फलं ददाति अस्ति नास्ति अस्ति माताजी चतुर्थवाक्यं बालकः मित्राय फलं ददाति पंचमवाक्यं बालकः गृहात् विद्यालयं गच्छति ఇంకెవరైనా చదువుతారండి बालकः गृहे वसति। बालकः गृहे वसति विनोदा अस्ति सप्तमवाक्यं रामस्य पत्नी सीता। अस्तु कति वाक्यानि सन्ति सप्तवाक्यानि सन्ति अत्र श्रद्धया पश्यन्तु षट् वाक्यपर्यन्तं प्रथमवाक्यतः षष्ठमवाक्यपर्यन्तं क्रियापदानि सन्ति सन्ति न सन्ति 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 माताजि क्रियापदानि बालकः पठति बालकः पुस्तकं पठति बालकः लेखन्या लिखति बालकः तत्र बालकाना बालकः लेखन्य द्वितीयवारं प्रेषितवती कविता शुद्धम् अस्ति बालकः मित्राय फलं ददाति बालकः गृहात् विद्यालयं गच्छति बालकः गृहे वसति अत्र सर्वेषु वाक्येषु क्रियापदानि सन्ति सन्ति न सन्ति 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 माताजि इत्युक्ते कारकम् इत्युक्ते क्रियाया निर्वर्तकं कारकं क्रियायाः निर्वर्तकं कारकं किमस्ति क्रियायाः निर्वर्तकं प्रथमवाक्यं पश्यतु एकवारं बालकः पठति माताजी प्लीज अनम्यूट करोतु माताजी अनम्यूट करोतु माताजी अनम्यूट करो तो हाँ धन्यवाद म्यूट अस्ति अनम्यूट शृणोतु श्रोतुं शक्नुवन्ति न शक्नुवन्ति शक्नुवन्ति माताजि अस्तु अधुना एकवारं वाक्यानि पश्यन्तु बालकः प्रथमवाक्यं किमस्ति बालकः पठति तत्र यदि पठति क्रियापदं नास्ति
न भवति चेत् तस्य अभिप्रायं शक्नुमः वयं न शक्नुमः। बालकः पठति खादति वदति क्रीडति किमपि न वदामः बालकः तस्य अभिप्रायं वाक्यस्य अभिप्रायं वयं शक्नुमः किं क्रियां विना क्रियां विना न न शक्नुमः। शक्नुमः। क्रिया लेकुण्डा क्रिया विना अहं न शक्नुमः वयं न शक्नुमः द्वितीयवाक्यमपि पश्यन्तु बालकः पुस्तकं पठति तत्र पठति निष्कास्य बालकः पुस्तकं पठति निष्कासयन्तु पठति न वदन्तु न लिखन्तु बालकः पुस्तकं किमपि अवगतम् बालकः पुस्तकं किमपि अवगतम् न अवगतं माताजि। तत्र क्रिया अनिवार्यमस्ति क्रिया किमस्ति अनिवार्यमस्ति तत्र क्रिया अनिवार्यमस्ति नास्ति अनिवार्यमस्ति क्रियां विना वाक्यनिर्माणं न भवति क्रियां विना तत्र पुस्तकं द्वितीया विभक्ति अस्ति तत्र किमस्ति वयं न जानीमः परन्तु बालकः पुस्तकं तत्र वाक्य अभिप्रायं जानीमः अवगन्तुं शक्नुमः किं न शक्नोति शक्नुमः इत्युक्ते तत्रापि क्रियापदस्य आवश्यकता अस्ति नास्ति अस्ति माताजि आवश्यकता अस्ति। तृतीयवाक्यमपि पश्यन्तु बालकः तत्र बालका अस्ति बालकः तत्र बालकः शुद्धं करणीयं द्वितीयवारं कविता शुद्धं प्रेषितवती तत् स्थापनीयम् आसीत् राघवेन्द्र महोदय द्वितीयवारं प्रेषितवती कविता भगिनी तत्र बालकः शुद्धमेव टङ्कणं कृतवती सा अस्तु चिन्ता नास्ति बालका न भवति बालकः लेखन्या तत्र लिखति क्रियापदं नास्ति वाक्य अभिप्रायम् अवगन्तुं शक्नुवन्ति सर्वे बालकः लेखन्या न शक्नुमः तत्रापि क्रियापदम् अनिवार्यं तत्रापि क्रियापदम् अनिवार्यमस्ति आवश्यकमस्ति बालकः मित्राय फलं ददाति न क्रियापदं वयं न लिखामः न वदामः तस्य अभिप्रायं किमपि नास्ति अवगन्तुं न शक्नुमः शक्नुमः अनन्तरं पञ्चमवाक्यमस्ति पञ्चमवाक्यं बालकः गृहात् विद्यालयं किमपि अवगन्तुं शक्नुवन्ति तत्र क्रियापदं नास्ति न शक्नुमः बालकः गृहात् तत्र बालकगृहात् तदा बालकः गृहात् गच्छति क्रियापदमस्ति तदा अवगन्तुं शक्नुमः बालकः गृहात् क्रियापदं नास्ति बालकः गृहात् विद्यालयं तत्र क्रियापदं नास्ति वाक्यं सम्पूर्णं भवति तत्र न भवति वाक्यं सम्पूर्णं भवति किम् न भवति न सम्पूर्णं भवति क्रियापदं न चेत् सर्वत्र क्रियापदस्य आवश्यकता अस्ति सर्वत्र किं कस्य पदस्य आवश्यकता क्रियापदस्य आवश्यकता अस्ति अन्यपदं बालकः गृहे वसति बालकः गृहे अहं बालकः गृहे वदामि भवन्तः शक्नुवन्तः
शक्नुवन्ति न। भवन्तः शक्नुवन्ति न शक्नुमः अर्थग्राह्यं सम्पूर्णं भवति वाक्यं न माताजि सम्पूर्णवाक्यं न भवति न शक्नोति न सम्पूर्णवाक्यम् इत्युक्ते इत्येतेषु वाक्येषु क्रियापदम् अनिवार्यम् अवगतं न अवगतम् अवगतम् अवगतं माताजि इत्येतेषु सन्दर्भेषु इत्येतेषु वाक्येषु क्रियापदम् अनिवार्यम् अनिवार्यं विना क्रियापदं वयं वाक्यनिर्माणं कर्तुं न शक्नुमः अवगतम् अवगतं अवगतं ఇప్పుడు నేను ఇప్పటి వరకు వాక్యాలు చదివాను కదా తెలుగులో ఒకసారి చూడండి బాలకః బాలకః నేను అక్కడ బాలకః అంటే మీకు అక్కడ అర్థమైతుందా అర్థమైంది. వాక్యం అంటే నా అభిప్రాయం అర్థమైతుందా మీకు అక్కడ అర్థం కాదు అర్థం కాదు మాతాజీ ఓం बालकः बालकः वदामि बालकः शब्दः अस्ति पदम् अस्ति बालकः वदामि मम अभिप्रायं भवन्तः अवगन्तुं शक्नुवन्ति न शक्नुवन्ति न शक्नुवन्ति माताजि न शक्नुवन्ति माताजि अतः किं किं జాతవంతః సర్వే మీ అందరూ ఏం తెలుసుకున్నారు దీంతో క్రియ అనేది కంపల్సరీ అనివార్యం అనివార్యం క్రియాపదం అనివార్యం షష్టమి విభక్తి పర్యంతం किं षष्ठी न सप्तमी अस्ति एकम् अहं विस्मृतवती रामस्य पत्नी सीता अत्र क्रियावाक्यमस्ति क्रियापदमस्ति रामस्य पत्नी क्रियापदं सीता नास्ति परन्तु अवगन्तुं शक्नुमः अभिप्रायम् अवगन्तुं शक्नुमः इत्युक्ते तत् कारकं नास्ति अतः पाणिनि महर्षिः पाणिनि मुनि उक्तवान् क्रियायाः निर्वर्तकं कारकम् क्रियायाः निर्वर्तकं क्रिया निष्पत्ति यत्र भवति क्रिया प्रयोजनं यत्र भवति तदेव कारकम् अवगतम् क्रिया प्रयोजनं क्रिया विना यत्र वाक्य प्रयोजनं न भवति क्रियायाः प्रयोजनं यत्र भवति तदेव कारकम् क्रियायाः प्रयोजनं यत्र भवति तदेव कारकम् अवगतम् तदेव कारकम् అదే కారణం ఎక్కడైతే క్రియా ప్రయోజనం కనబడుతుందో ఏ వాక్యంలో క్రియా ప్రయోజనం అవగతం నా అవగతం అవగతం మాతాజీ మాతాజీ క్రియా వినా రూల్ పేరెంట్ అండి రూల్ యాజ్ ఇట్ ఈస్ క్రియా వినా క్రియాయాః నిర్వర్తకం కారకం క్రియాయాః నిర్వర్తకం కారకం क्रियायाः निर्वर्तकं कारकम् इत्युक्ते क्रियासिद्धि यस्मिन् स्थाने भवति यस्मिन् वाक्ये भवति तदेव कारकम् अत्र पश्यन्तु बालकः द्वितीयवाक्ये पुस्तकं तृतीयवाक्ये लेखन्या चतुर्थवाक्ये मित्राय पञ्चमवाक्ये गृहात् षष्ठ वाक्ये गृहे अत्र बालकः प्रथमा विभक्ति एकवचनम् अस्ति अस्ति नास्ति अस्ति पुस्तकं पुस्तके पुस्तकानि पुस्तकं पुस्तके पुस्तकानि पुस्तकम् अत्र द्वितीया विभक्ति एकवचनं लेखन्या तृतीया एकवचनं मित्राय देवाय मित्राय चतुर्थी एकवचनं नपुंसकलिङ्गं
गृहात् गृहात् पंचमी नपुंसकलिंगम पंचमी एकवचनं एकवचनं गृहे गृहे గృహమునందు सप्तमी సప్తమి विभक्ति सप्तमी विभक्ति अकारान्त एकवचनं नपुंसकलिंग सप्तमी एकवचनं इत्युक्ते यत् क्रिया याः आवश्यकता अस्ति तत्रैव कारकं भवति। अतः पाणिनि मुनि उक्तवान् क्रियायाः निर्वर्तकं कारकं। सम्बन्धः अस्ति। रामस्य पत्नी सीता, सीता राम, रामस्य पत्नी, तयोः सम्बन्धः अस्ति, पति पत्नी सम्बन्धः अस्ति, अस्ति नास्ति? तत्र क्रियां विना अपि वयं अस्माकं प्रयोजनं सिद्धं कर्तुं शक्नुमः। सम्पूर्णभावना तत्र वयम् अभिव्यक्तुं शक्नुमः।